कार्यक्रम के पुण्यार्जक हैं श्री 1008 श्री दिगंबर जैन ज्ञानोदय महा अतिशयकारी तीर्थ क्षेत्र नारेली जी, अजमेर, राजस्थान। भुजयोग निमिषा अर्हंत मुन्नत पद प्रथमा विनाम तन्मूर्त शोध विधिम करेश। अत वंदना पूर्वचन सकल भाव पूजा बंद श्री पंचीकर भक्ति पुष्पम कार्य करोमि 9 बार नमोकार। तदितरा प्रतिमाजिनस्य संस्थापयन्ति पुरोहोति मुखादयस्ता सद्भाविलब्धि समयादि निमित्त योगा तत्तैव विमुज्जल कुसुमं क्षिपामि दिव्य पुष्पांजलिं क्षिपामि। श्री का लिखो। श्रीपीठ क्लप्ते विसिदाक्षितो गए श्री प्रस्तरे पोड़ि कल्पे श्रीभक्ति के चंदिमसीर्ति वार्ता सत्यापयन्ते श्रियमां लिखामि। ओम यम श्रीकालेखनम करोमि। पांडुक पर हाथ लगाएं। हाँ, हाथ लगा लो। कनकादि क्रम्रं पाविनं पुण्यकारिणं स्थापयामि परम पीठे चिनस्पनाय भक्तिता। ओम श्री पीठ स्थापनं करोमि। चामर सोदर पण पीठ कोम्ब तलद्दुजातप निवारक भूषिताग वरदसनंद जय पाटि पदाबली सिंहासने जिन भवतमहंसयामि विश्वादिषु वीरान्तां जन्मप्तजिष्णुचर्चितान् स्थापयामि शेकाय भक्तापीठे महोत्सव। तिष्ठ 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 देवेदौ सुरेन्द्र क्षीराब्धिवारिरपु वयदोद्कोम्ब तस्तं दिशानि विविभावे यथाहणीय संस्थापये कुसुम च धनभूषिताग सात कुंभे कुंभोगान क्षीराब्धिस्ते पूरितान स्थापयामि जिन स्नाने चंदनाजी सुचर्चितान्। ओम श्री चतुर्कुर चतुर्कलश स्थापनं करोमि। अर्घलो। आनंद निर्भर सुर प्रमदादिगान बाधित पूर जय सा कलाप सस्त उद्गीयमान जगति पति कीर्ति मेना पितस्थलीं वसुविदा चरयोल्लसामि। ओम स्नायपिताय जिनाय अर्घम निर्पान्ते प्रवन्दिनि तप्त गत्वापि भक्तिवसितः परमादिदेवं त्वं स्वीय कल्मषगणोन्मथनाय देव शुद्धोददैरभिनयामि महाभिषेकम्। अभिषेक करे। ओम ह्रीं श्रीं क्लीं ऐं अर्हं बं मं हं सं तं पं बं बं मं मं हं हं सं सं तं तं पं पं झं झं झिबीं झिबीं छिबीं छिबीं द्रां द्रां द्रीं द्रीं द्रव द्रव नमवते भगवते श्रीमते भगवत जन शांति स्वाहा। तीर्थोत्तम भवैनीरे क्षीरवादिरूपे स्नापयामि जन्मात्तन जिनान् सर्वादि सिद्धितान्। ओम दृश्य विश्वादि वीरान्ताञ्जलि स्मप्यामिति स्वाहा। ओम दृश्य विश्वादि वीरान्ताञ्जलि स्मप्यामिति स्वाहा। ओम दृश्य विश्वादि वीरान्ताञ्जलि स्मप्यामिति स्वाहा। सकल भुवननाथं तं जिनेन्द्रं सुरेन्द्रं स्तमतं स्नातकं स्नापयाम इति प्रवृत्तभातं भोक्तिशान भोक्ति लक्ष्मी। ओम दृश्य विश्वादि वीरान्ताञ्जलि स्मप्यामिति स्वाहा। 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 कुंतनाथ तरनाथ भगवान की जय। शांति धारा प्रारंभ करते हैं। ओम ॐ ह्रीं श्रीं क्लीं ऐं अर्हं बं मं हं सं तं पं बं बं मं मं हं हं सं सं तं तं पं पं झं झं झिबिं झिमिं क्षीं क्षीं द्रां द्रां द्रीं द्रीं द्राव द्राव नमवते भगवते श्रीमते। ॐ ह्रीं क्रों मं पापं खण्डे खण्ड जय जय दय दय पच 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 पच। ॐ नम रं झां झिबिं छिबिं हां सं झं या सा छां छीं छौ छे छं छं छा छिबीं ह्रां ह्रीं ह्र ह्र ह्रा द्रां द्रीं द्राव द्राव नमोहते भगवते श्रीमते ठाठा। भारत वर्ष में जितने आचार्य मुनि आदि का छुल्लक छुल्लिका हो समस्त आरोग्रह श्री मंगल भावना श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु कल्याणमस्तु स्वाहा। एवं अस्माकं कार्य सिद्धार्थं सर्वज्ञतम श्री सर्व परमेष्टि परम पवित्राय नमो नमः। अस्माकं समस्त शांतिधारकर्ता श्री शांति भट्टारक पाद सद्धर्म शिवरस्तु सद्धर्म स्व स्पर्श स्वर्ग प्रसुदन्तुना। ओम विश्वादय श्री वर्धमान प्रचित्र स्थिति अरहंतो भगवंत सर्वज्ञ परम अस्माकं श्रावक श्रेष्ठ श्री विमल जी सुषमा जी शादी की सालगिरह की मंगल भावना रानू जैन मयंक जैन मोनांग जैन मैत्री जैन के IIT में परीक्षा में सफलता हेतु ARG city Ajmer निवासी समस्त परिवार से निर्मला जी विशाल जी अविनाश जी लविश जैन लाइसा जैन कमला जैन समस्त मनीष जैन देवेश जैन देवर्ष जैन हितांशी जैन कलकत्ता निवासी समस्त परिवार से समस्त विधानकर्ता समस्त तीर्थरक्षक समस्त गौरक्षक श्री अयान जैन के जन्म की मंगल प्रमोद जैन करुणा जैन विनोद जी वर्षा जैन पारुल जैन नमिता जैन प्रांजल जी सृजना जैन अनिका जैन अवनी जैन अक्षांश जैन भारती जैन परिवार लखनऊ निवासी समस्त परिवार से नितिका जैन अंशिका जैन मनोज जैन अपूर्व जी भव्य जैन दिल्ली निवासी समस्त परिवार से अनिल जी सम्यक जैन अभिलाषा जी प्रीत जैन भोपाल निवासी समस्त परिवार से महावीर जी नीता जैन अंकित जैन प्रियंका जैन विवेक जैन खुशबू जैन यथार्थ जैन भूवि जैन मुदित जैन समस्त टोंगे परिवार केकड़ी निवासी समस्त मंगल भावना डॉक्टर बनमाला जी कोरिया चित्तौड़गढ़ निवासी समस्त परिवार से ओजस जी सुभाष जी सुनील जैन राजीव जैन उज्जवल जैन अंकुर जैन यश जैन भव्य जैन लालटनगंज समस्त परिवार से विमल कुमार जी सुषमा जी शादी की साल मंगल भवन रानू जैन मयंक जैन मोनांक जैन अजमेर निवासी समस्त परिवार से आनंद जी सुधा जी दिल्ली निवासी समस्त परिवार से खुशबू जैन अर्पित जैन शादी की सालगिरह की मंगल भवन दाहोद निवासी समस्त परिवार से विनय कुमार जी वंदना जैन दिल्ली निवासी समस्त परिवार से सौरभ जी चौधरी जन्म की मंगल भवन धन कुमार जी सुषमा जैन सौरभ जैन मीनू जैन अंकित जैन चौधरी सपरिवार खुरई निवासी समस्त परिवार से शशांक जी गोदा आरोग्यतम शीघ्र स्वस्थ किशनगढ़ निवासी समस्त शांति धारकर्ता सकल दिगंबर जैन समाज भारतवर्षा यह मित्रम च सिद्धंत अनुबंतु सद्धर्म काश्य मित्रम च सिद्धं पृच्छन्तु नः। ओम नमोते भगवते श्रीमते श्री पार्श्वतंका श्रीरत्न रूपाय दिव्य तेज मूर्ति प्रभा मंडल मंडिता द्वादश कृषित अनंत चतुष्टय सहिताय समोषण केवल ज्ञान लक्ष्मी शोभिताय अष्टादश परम परत्र सम्यक ज्ञान सम्य सिद्धाय बुद्धाय अजराय अभय अस्माकं समस्त शांति धारकर्ता श्रावक श्रेष्ठ श्री विमल जी सुषमा जी शादी की साल मंगल रानू जैन मयंक जैन मोनांक जैन मैत्री जैन IIT में परीक्षा में सफलता हेतु ARG city Ajmer निवासी समस्त परिवार से निर्मला जी विशाल जी अविनाश जी रवीश जैन लाइसा जैन कमला जैन मनीष जैन देवर्ष जैन हितांशी जैन कलकत्ता निवासी समस्त परिवार से आयान जैन के जन्मदिन श्री मंगलना प्रमोद जी करुणा जैन विनोद जैन बारसा जैन पारुल जैन नमिता जैन प्रांजल जी सृजना जैन अनिका जैन अवनी जैन अक्षांश जैन भारती जैन परिवार लखनऊ निवासी समस्त परिवार से नितिका जी अंशिका जी मनोज जैन अपूर्व जैन भव्य जैन दिल्ली निवासी समस्त परिवार से श्रावक श्री अनिल जी सम्यक जी अभिलाषा जैन प्रीत जैन भोपाल निवासी समस्त परिवार से महावीर जी नीता जैन अंकित जैन प्रियंका जैन विवेक जैन खुशबू जैन यथार्थ जैन भूवि जी मुदित जैन समस्त टोंगे परिवार केकड़ी निवासी समस्त मंगलभना डॉक्टर बनमाला जी कोरिया चित्तौड़गढ़ निवासी समस्त परिवार से ओजस जी सुभाष जैन सुनील जैन राजीव जैन उज्जवल जैन अंकुर जैन यश जैन भव्य जैन लालटनगंज निवासी समस्त परिवार से विमल कुमार जी सुषमा जैन वर्षगांठ की मंगलवार विभाग रानू जैन मयंक जैन मोनांक जैन अजमेर निवासी समस्त परिवार आनंद जी सुधा जी दिल्ली निवासी समस्त परिवार से खुशबू जैन अर्पित जैन शादी की सालगिरह मंगलवार दाहोद निवासी समस्त परिवार से विनय जी वंदना जैन दिल्ली निवासी समस्त परिवार से सौरभ जी चौधरी जन्मदिन की मंगलवार धन्य कुमार जी सुषमा जैन सौरभ जैन मीनू जैन अंकित जैन चौधरी परिवार खुरई निवासी समस्त परिवार से शशांक जी गोधा आरोग्यतम किशनगढ़ निवासी शीघ्र स्वास्थ्य मंगल भावना समस्त शांति धरकर्ता व्याधिं घ्नन्तो व्याधिं घ्नन्तो व्याधिं घ्नन्तो श्री जिनाभिषेकम पूजन प्रसाद अस्माकं समस्त शांति धरकर्ता सेवकानां सर्वदोष रोग शोक भय पीड़ा विनाशनम भवतो। ओम नमोते भगवते प्रेक्षिणास से दुष्कुणसा दिव्य तेजोमूर्ति नमासि शांतिनाथाय शांति कराय सर्व विघ्न विनाशन सर्व विनाशन सर्व विनाशन सर्वारिष्ट शांति कराय। ओम ह्रां ह्रीं सियाओ सरमा मम सर्वज्ञ शांतिं कुरु कुरु मम सर्वतुष्टिं कुरु कुरु मम। सर्वपुष्टिं कुरु कुरु स्वाहा। मम कामां रति कामां वलि कामां क्रोधं पापं विरं च अग्निवायुभयां सर्वशत्रुविघ्नां सर्वोपसर्गां सर्वघ्नभयां सर्वराजभयां सर्वचौदुष्टभयां सर्वसत्सिंहादिभयां सर्वभयां सर्वदोषवदनुच सर्वपरमन्त्रां सर्व आत्मघातं परघातं च सर्वसुरोगं कुक्षिरोगं मच्छिरोगं स्वरोगं जयरोगं च सर्वनर्मारें सर्वजसगोस्मय सुमारें सर्वसधान वृक्षलता गुलपत्त पुष्प फलमारें सर्वराष्ट्रमारें सर्वपूर्विता साकनी डाकनी भयाने सर्ववेदनीयां सर्वमोहनीयां सर्वस्मारें अस्माकं समस्त शांतिधारकर्ता समस्त तीर्थरक्षक समस्त गौरक्षक समस्त विधानकर्ता समस्त परिवारस्य अशोक रंजन दुखाने अशोक रंजन दुखाने अशोक रंजन दुखाने दुष्ट जन कितान मंत्र तंत्र दृष्टि शक्ति सुदुष्टान सर्व दुष्ट देव दानव वीर ननहस गुरुदोषान सर्वाष्ट कुल नाग जनित विस्वयानि सर्व स्थावर जंग सर्व दोषान सर्व संगाष्ट पदादि कृदोषान पर शत्रु कृत विदेशणम मोहन वशीकरणादि कृदोषान ओम अस्मभ्यं चक्र विक्रम सत्य तेजो बल स्वर भी शांति पूरा पूरा सर्व जीवानंदनाम सर्व जनंदनाम सर्व अभ्यानंदनाम सर्व गोकुलम च सर्व राजानंदनाम सर्व ग्राम नगर गेट करवट संभानंदनाम सर्वानंदनाम कुरु कुरु स्वाहा। इस सुगंध कुल व्याधि विसन भजितम अभ्यंशु स्वस्तिरस्तु विद्यते श्री शांतिरस्तु तथास्तु। सिंहस्तु तथास्तु। जयस्तु तथास्तु। मार्गस्तु तथास्तु। अस्माकं समस्त शांतिधारकर्ता सकल दिगंबर जिन समाज भारत वर्ष तुष्टिरस्तु तथास्तु। पुष्टिरस्तु तथास्तु। समृद्धिरस्तु तथास्तु। कल्याणमस्तु तथास्तु। सुखमस्तु तथास्तु। वृद्धिरस्तु तथास्तु। दीर्घरस्तु तथास्तु। कुलगुत सदा सन्तु तथास्तु। सद्धर्म सबलविद्यरस्तु तथास्तु। ओम ह्रीं श्रीं क्लीं सियाउसा अनाहत विद्याय रमोलिहन्तं ससन्तिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं सियाउसा अनाहत विद्याय रमोलिहन्तं ससन्तिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं सियाउसा अनाहत विद्याय रमोलिहन्तं ससन्तिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं सियाउसा अनाहत विद्याय रमोलिहन्तं ससन्तिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं सियाउसा अनाहत विद्याय रमोलिहन्तं ससन्तिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं सियाउसा अनाहत विद्याय रमोलिहन्तं ससन्तिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं सियाउसा अनाहत विद्याय रमोलिहन्तं ससन्तिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं सियाउसा अनाहत विद्याय रमोलिहन्तं ससन्तिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं सियाउसा अनाहत विद्याय रमोलिहन्तं ससन्तिं कुरु कुरु स्वाहा। आयुर्बल्लिविलासं सकल सुत्तनुत्त सनल्पं धीरं वीरं शरीरं चित्तीकीर्तिं सिद्धिं वृद्धिं समृद्धिं प्रत्यय स्पै दुश्चय प्रतापं कांतिं शांतिं समाधि वितरुजत्तमा शांतिधारा संपूजिकानां पितपालिकानां यतीन्द्रिशामन्य तपोधनानां दिशाष्टिराष्ट्रस्य पुरस्य राज्ञ करो तो शांतिं भगवान जिनेन्द्र करो तो शांतिं भगवान जिनेन्द्र करो तो शांतिं भगवान जिनेन्द्र। उसमें लगा लो छत में हाथ। छत्रत्रयं तवे विभाति शशाङ्गिकान्त मुचेस्ततं स्थिगिते भानुकर प्रताप मुक्तापल पिकर जाले बिबद्ध शोभा विज्ञापयति जगतः परमेश्वरत। ओम अष्टपद छत्र स्थाप्यामि चबल्लु चामरु चारु शोभा विभ्राजते तवे वपु कलदौत कांता उच्च सांग शुचि निर्जय बारिदार मुचेष्टतम सुरगिरे सात कुंभ। ओम अष्टपद चमद स्थाप्यामि अर्घलो पानीय चंदन सदा क्षत पुष्प पुंज नैवेद्य दीपक सुदु विफल ब्रजेन कर्माष्टिका कृतन वीर मनंत शक्ति संपूजयामि महेशां महेशां निधान। ओम अभिषेकांते विश्वादुतमरकं स्वाहा। तीर्थ निजीशो दविलीकृतासा सिद्धोक्षिदाक्षि भविदो के महागदान सद्भव्यहज्जनति पङ्किकवन्दिकल्प इयं जिना सतति शान्तिकरा भवन्तु। ओम अभिषेकान्ते सन्तति पुष्पांजलिं क्षिपामि। ओम। सभी से सादर जय जिन्हें बंधुओं, इस समय ज्ञानोदय तीर्थ क्षेत्र में सभी तरह का निर्माण कार्य बहुत ही तेज़ी से चल रहा है। सब तरफ चारों तरफ जो निर्माण कार्य चल रहा है, हमारे कुछ निर्माण कंप्लीट भी हो गए हैं, जैसे कि 30 चौबीसी के अंदर 720 प्रतिमाएं विराजमान होगी। ये 720 प्रतिमाओं में कुछ प्रतिमाएं बाकी है, जिसकी न्योछावर राशि 5 लाख रुपए रखी गई है। 15 इंची की श्वेत पाषाण की प्रतिमा विराजमान होगी पद्मासन परिकर सहित। आपको वो प्रतिमा महाराज यहाँ पे पंचकल्याणक के समय आपको ऊपर लेकर जाने की, विराजमान करने की पूरी आपके हाथों से विराजमान होगी। सभी से निवेदन है, कुछ ही प्रतिमाएं बाकी है। महाराज श्री आने के बाद तो आप जानते हैं प्रतिमा आपको मिलेगी नहीं। जिन्हीं भी महान भावों को 30-24 के अंदर प्रतिमा विराजमान करनी है तो हमारे क्षेत्र पर संपर्क करें। सुबह जब जिनवानी चैनल पे शांति धारा आती है तो उस समय उसके अंदर मोबाइल नंबर चलते हैं, आप उनसे भी संपर्क कर सकते हैं। 30-24 की प्रतिमा आप जरूर विराजमान करें। त्रिकाल 24 का 72 जिनालय है, जिसमें से वर्तमान के 24 जिनालय तो पूर्व में बन गए थे। 48 जिनालयों का काम चल रहा है बहुत तेज़ी से। लगभग 4 महीने में सभी 48 मंदिर बनकर तैयार हो जाएंगे। ऐसे ही हमारे गौशाला, आधुनिक गौशाला जो महाराज श्री की सोच है उसके मुताबिक बन रही है। उसमें गौ माता का हॉस्पिटल बन के तैयार हो गया है और 5 शेड वो भी बन के तैयार हो गए हैं, जिसकी एक शेड की लंबाई 50 फीट चौड़ाई, 240 फीट की लंबाई के शेड बनकर तैयार हुए हैं। एक भूसा का पूरा डोम बनकर तैयार हो गया है। क्षेत्र पे सभी तरफ कार्य चल रहे हैं। जैसे कि आपको फिर मैंने वो कहना चाहूँगा, 30-24 में जो 720 प्रतिमाएं हैं उसमें शेष ही प्रतिमा बाकी है। आप अपना उसके अंदर नाम लिखा सकते हैं और पुण्य कमा सकते हैं। और जिन जिन दातारों ने हमारे यहाँ पर न्योछावर राशि बोल रखी है उनसे हम निवेदन करते हैं, कृपया अपने दान की राशि शीघ्र भिजावें। धन्यवाद। जय जिनेन्द्र। इस कार्यक्रम के पुण्यार्जक थे श्री 1008 श्री दिगंबर जैन ज्ञानोदय महाअतिशयकारी तीर्थ क्षेत्र नारेली जी, अजमेर, राजस्थान।